श्रीगुरुभ्यो नमः श्रीवादिराजतीर्थं कृतनवग्रहस्तोत्रं भास्वान्मे भासयेत् तत्त्वं चन्द्राश्चाह्लादकृद्भवेत् मङ्गलो मङ्गलं दद्या बुधश्च बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च शम्प्रापयतु केतुः केतुं राहुर्मे राहुर्मेरहेद्रोगं ग्रहाः सन्तु करग्रहाः नवं नवं ममेश्चर्यं दिशन्त्वे ते नवग्रहा शनिधिनमणे सूनो अनेकगुणसन्मणे अरिष्टं हरमैविष्टं कुरु मा कुरु सङ्कटं हरेरनुग्रहार्थाय शत्रूणां निग्रहाय च यति प्रोक्तं ग्रहस्तोत्रं सदा पठेत् इति श्रीवादिराज नवग्रहस्तोत्रं सम्पूर्णम्